സർവപ്രഥമ ദ പ്രണമക ഗു ദവ്രണമ മഹാദേവ മഹാദേവ ദ പ്രണ एकदम शांतवा महसूस तुम्हाला जाणवते ऊर्जा आणि ही ऊर्जा आपल्या शरीरात अगदी पावलापासून महसूस करा आपल्या अनाहत चक्रात लक्ष द्या आपलं चक्र हे खूप विस्तारत आहे चारी बाजूने आणि इथे संपूर्ण गुरुतत्व महादेव महादेवी आहेत या तत्वाशी यार जी एक रूप मामास्ट्रेस पूर्ण अपने एक रू आपल्याला आपले कुळ पुरुष दिसते गोत्राचे ऋषी जी तुमचं गोत्र आहे त्याचे ऋषी आपलं कुलदैवत संपूर्ण गुरुतत्व आहे महादेव आणि महादेवी आहेत तुम्ही ज्या परमेश्वराला मानता म्हणजे दत्ताला मानत असाल तर दत्त दिसतील श्रीकृष्ण श्रीमती राधाराणी दिसतील श्रीराम माता सीता तुम्ही ज्यांना मानता ते तुम्हाला दिसतात आणि इतकं मोठं हृदय तुमचं झालंय त्या हृदयात ऊर्जेला बघा स्पंदनांना महसूस करा एक खोल श्वास हृदयापर्यंत पूर्णपणे जोडून घ्या स्वतःला जो काही संदेह आहे शंका आहे ती निघून गेली आहे एकदम शांतवा मास्टर्स शांत सहज चलते चलो मेरे दोस्तों शशाङ्काङ्गम् नागयज्ञोपवेदिनम् याघन्मोत्तरीयञ्च वरेण्यमभयप्रदम् कमण्डलवक्षसोत्रानाद्धारिणम् शोधपादिनम् ज्वलन्तम् वेङ्गलजटा शिखावज्ञोतधारिणम् ऋषस्कन्धसमारोढम् मुमादेहा दिग्देवता समायुक्तम् सुरा सुरनमस्कृतम् नित्यम् दशाश्वतम् शुद्धम् सुममक्षरमव्ययम् सर्वो व्यापिनमीशानम् रुद्रम् मे विश्वरोपिनम् एवम् जात्वा द्विजः सम्यक् तथो यजनमारभेत् अथातो रुद्रस्नानार्चनाभिषेकविलिङ्गाख्यास्यामः

कण्ठे बसवस्तिष्ठन्तु पत्रे सरस्वतीतिष्ठतु मादिकयोर्वाजस्तिष्ठतु नयनयोश्चन्द्रादित्योष्ठेरा वर्णयो रश्विनोतिष्ठेण राटे रुद्रास्तिष्ठन्तु मूर्ध्वादित्यास्तिष्ठन्तु शिरसि महादेवस्तिष्ठतु शिखायाम् वामदेवस्तिष्ठतु कृष्णे तिष्ठतु पुरदः शोरे तिष्ठतु पार्श्वजो शिवाशङ्करो तिष्ठेताम् सर्वतोपायश्चिष्ठतु भो बहिः सर्वतो परिवृतस्तिष्ठतु अमृते अमृतम ब्रमे आयुर्वे प्राणे श्रुत प्राणो हृदय कृतजंह अहमृते अमृतम ब्रमे सूर्यो मे चक्षुषिश्रिता चक्षुर्दजि अहमृते अमृतम ब्रमजि चंद्रमा मे मनशिश्रिता मनोहृदि अहमृदे अमृतम ब्रह्मणि जो मे श्रोत्रेता श्रोत्रुम हृदय त मयि अहम अमृतम ब्रह्मणि आेतृदृदि अहमृदे अमृतम ब्रह्मे मे शरीर स्वीर तुम हृदय कृल महि अहम मृदे अमृतम ब्रह्मणि ओषधि वनस्पत मे नोम सुश्रिता लोमाधि हृदय प्रलयं महि अहमृत अमृतम ब्रह्मणि इंद्रो मे भलेय हृदय हृदय महि अहम दे अमृतम ब्रम्मणे पद्मों में मोर्धिश्रुद मूर्ध हृदय हृदय महि अहमृह अमृतम ब्रह्मणे ईशानो मे मनोश्रुता मनद हृदय महि अहमृ दे अमृतम ब्रह्मणे आत्मात्मन आत्मा हृदये हृदयम् मये अहमृतेः अमृतम् ब्रह्मणि पुनर्म आत्मा पुनरायुरागा स्वरूपो यो सापादित्यम् परमपुरुषस्वता नमः शिवायति भीतम् शिवधराय यदि शक्तिः महादेवायति कीटकम् श्रीसाम्बसदा शिवप्रसादसिद्धे जपे विनियोगः ॐ अग्निहोत्रात्मने अङ्गृष्टा

गोदण्डहस्ताः रक्षा रुद्राक्षमाला प्रकटित विभवा शाम्भवाद्राश्रीरुद्रसोक्तप्रकटित विभवानः प्रयच्छन्तु सौक्षम् ॐ गणपतिगुम्भवामहेकविङ्गदीनामपमश्रमस्तवम्

श्रेयस्थमे मत्स्यस्तमे यशस्तमे भगस्तमे द्रविनञ्ज मे निन्ताय मे धक्ताय मे क्षेमस्तमे धृतिष्ठमे विश्वन्तमे महस्तमे संविष्ट मे नाञ्जमे सोस्तमे प्रसोस्तमे श्री मृतं च मे मदञ्ज मे लक्ष्मञ्च मे रामयश्च मे देवातुश्च मे देभा मे न मित्रञ्च मे भयं च मे सुखं च मे शयनं च मे शोषाच मे सुजिनञ्च मे ॐ शान्तिः शिव न वा शिवम् बभोवदेधनः शिवा श्रव्यायातपदया नो रुद्रमृणया यादेशिवाधनोरघोरा प्रकाशिनी दयानस्तनवाचन्द्रमयाभिन्दापि चाकशीः यामि शृङ्गरिषन्दमस्तेऽपि पर्षस्तरे शिवाङ्गेद्रताङ्गम् शेर्पुरुषञ्जगे

असो जेहस्य भगवानोहन्धेभ्यो नमः प्रबलं च जन्मनस्तमुखयोराग्निरोच्यास्तवो बपतद्यधनस्तकुं सहस्राक्षसदे सुधे निषेद्यशल्याणामुस्यो नः सुमना भवनकपद्यो मानवागुम्बुद

असो यदि शुखिस्तवारे अस्मन्निधे हितं नमस्ते अस्तु भगवन् विश्वे क्षेमदे पथेनां पदयेन मो नमो वक्रुहाय विव्याधिनेन्नानां पदये नो नमो हरिणेनायोपवीतिने पुष्टानां पदयेन मो नमो भवस्य हेद्ये जगतां पदये नो नमो रुद्राय गतामिने क्षेत्राणां पदये नो नमः सूदाय हन्दाय वनानां पदये नो नमो रोहिताय स्थपदये वृक्षाणां पदये नो नम

जिणश्रुतिमजेतस्कराणां पदयेन मो नमो नमो वञ्चके पलिवञ्चलेस्तायूनां पदयेन मोनमानिचेन वे पलिधरायारण्डानां पदये न मो नमस्य नमो नमो पदयेन मोनमोऽध्वो नञ्जरद्धगन्धानां पदये नो नमोस्तेशिने गिरिजराय गुरुन्दानां पदयेन मोनमनिशमध्वोद विभ्यस्तभो न मो नमः आबन्वानेभ्यप्रति दधानेभ्यस्तभो नमो नमः आयच्छद्वोभ्यस्तभो न मो नमाश्यो विद्वद्भो न मो नमः आसेनेभ्यश्च यानेभ्यष्टभो न मो नमः स्वभो याकृष्टभो न मो नमस्तिष्ठद्वधा वद्भो न मो नमः स्वभाभ्य स्वभावलेद्भ्यस्तभो नमः

ச்சலேபோனாலஞ்சோன <laughs>

जय जिमदे जनमस्तेष्णे जेदाज्ञिने जनमस्वायधाय जगघन्मने जनमस्वत्याय दपत्याय जनमस्ताय मेद्याय जनमस्वोध्याय जस्याय जनमो नाद्याय जय चन्द्राय जनमतोय दापत्याय जनमोहस्याय दाभस्याय जनमो मेध्याय ज विद्युत्याय जय

ज नियाय चपथ्याय जनम्कुमशिराय दक्षयनाय जनमत्खने हत जनमोस्याय्याय जगेशय जनम्काय जघंगलेय जनमोद्याय जनभेस्याय जनम्भाग्या

आपण पूर्णपणे महादेव आणि महादेवी या उर्जेशी एकरूप होऊन गेलो ते जसे आपल्या अंतरंगात आहे तसे प्रत्येकाच्या हृदयात आहे प्रत्येकाच्या अंतरंगात आहे आपल्या डोळ्यांना माऊलीनं हे ज्ञानाचं अंजन लावलेलं आहे तिकडे यो मास्टर्स सगळ्यांना आधी प्रणाम करा संपूर्ण गुरु तत्वा, देवी तत्व, संपूर्णगुरतत्वी सूर्यनारायण महादेव महादेवी श्रीकृष्ण श्रीमती राधा श्री श्रीराम श्री माता सीता मारुतिरा सब प्रणाम अपने रजा मागते दोन हाथ अपना अपने डोक मास्टर्स पूर्ण शांत करा दोनों हाथ अपने सुंदर डोले में पास छी दो एक शून्य हलूवर डोले को या विश्वनाथ आशीर्वाद या विश्वास सत्यल्यान होता है, या विश्वास सभी ध्यानी, ज्ञानी अनिशाकारीय, सभी क्षेत्र करी, क्षेत्र मजबूर काम का कार्य के हिस्से ने इस त्रियां मुली, बाई, वस्त्र पशु, पक्षी, अमिस सभी सुरक्षित तबों का निर्माण करता है। ल्यान मस्त, सगना खूब डीप ध्यानात होते तुम्हें रहा अच्छी इच्छा है खूब खूब धन्यवाद नमस्कार जय श्री राम